श्री गुरुभ्यो नमः हरिः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ तत् सवितुः वरेण्यं भर्गः देवस्य धीमहि धियः यः नः प्रचोदयातिति प्रचोदयात् ॐ तत्सवितुः सवितुर्वरेण्यं वरेण्यं भर्गः भर्गो देवस्य देवस्य धीमहि धीमहीति धीमहि धियो यः यो नः न प्रचोदयात् प्रचोदयातिति प्रचोदयात् ॐ तत्सवितुः सवितुस्तत्तत्सवितुः सवितुर्वरेण्यं वरेण्यगं सवितुः सवितुर्वरेण्यं वरेण्यं भर्गो भर्गो वरेण्यं भर्गः भर्गो देवस्य देवस्य भर्गो भर्गो देवस्य देवस्य धीमहि धीमहि देवस्य देवस्य धीमहि धीमहीति धीमहि धियो यो यो धियो धियो यः यो नो नो यो यो नः नः प्रचोदयात् प्रचोदयान्नो नः प्रचोदयात् प्रचोदयादिति प्रचोदयात् ॐ तत्सवितुः सवितुस्तत्तत्सवितुर्वरेण्यं वरेण्यगं सवितुस्तत्तत्सवितुर्वरेण्यं सवितुर्वरेण्यं वरेण्यगं सवितुः सवितुर्वरेण्यं भर्गो भर्गो वरेण्यगं सवितुः सवितुर्वरेण्यं भर्गः वरेण्यं भर्गो भर्गो वरेण्यं भर्गो देवस्य देवस्य भर्गो वरेण्यं भर्गो देवस्य भर्गो देवस्य देवस्य भर्गो भर्गो देवस्य धीमहि धीमहि देवस्य भर्गो भर्गो देवस्य धीमहि देवस्य धीमहि धीमहि देवस्य देवस्य धीमहि धीमहीति धीमहि धियो यो यो धियो धियो यो नो नो यो धियो धियो यो नः यो नो नो यो यो नः प्रचोदयात् प्रचोदयान्नो यो यो नः प्रचोदयात् न प्रचोदयात् प्रचोदयान्नो नः प्रचोदयात् प्रचोदयादिति प्रचोदयात् ॐ प्रचोदयान्नो यो धियः धीमहि देवस्य भर्गो वरेण्यगं सवितुस्तत् ॐ प्रचोदयान्नो नः प्रचोदयात् प्रचोदयान्नो यो यो नः प्रचोदयात् प्रचोदयान्नो यः प्रचोदयादिति प्रचोदयात् नो यो यो नो नो यो धियो धियो यो नो नो यो धियः यो धियो धियो यो यो धियः धिय इति धियः धीमहि देवस्य देवस्य धीमहि धीमहि देवस्य भर्गो भर्गो देवस्य धीमहि धीमहि देवस्य भर्गः देवस्य भर्गो भर्गो देवस्य देवस्य भर्गो वरेण्यं वरेण्यं भर्गो देवस्य देवस्य भर्गो वरेण्यं भर्गो वरेण्यं वरेण्यं भर्गो भर्गो वरेण्यं
वरेण्यगं सवितुस्सवितुर्वरेण्यं भर्गो भर्गो वरेण्यगं सवितुः वरेण्यगं सवितुस्सवितुर्वरेण्यं वरेण्यगं सवितुस्तत्तत्सवितुर्वरेण्यं वरेण्यगं सवितुस्तत् सवितुस्तत्तत्सवितुस्सवितुस्तत् तदिति तत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ।